एकपञ्चाशं दशकं 51 अघासुरनिग्रहः वनभोजनं च। कदाचन व्रजशिशुभिः समं भवान् वनाशने विहितमतिः प्रगेतरां समावृतो बहुतरवत्समण्डलैः सतेमनैर्निरगमदीशजेमनैः विनिर्यतस्तव चरणाम्बुजद्वयात् उदञ्चितं त्रिभुवनपावनं रजः महर्षयः पुलकधरैः कलेबरैः उदूहिरे धृतभवदीक्षणोत्सवाः प्रचारयतीयविरलशाद्वले तले पशून् विभो भवति समं कुमारकैः अघासुरोऽन्यरुणदघायवर्तनीं भयानकः सपदि शयानकाकृतिः महाचलप्रतिमतनूर्गुहानिभ प्रसारितप्रथितमुखस्य कानने मुखोदरं विहरणकौतुकाद्गताः कुमारकाः किमपि विदूरगे त्वयि प्रमादतः प्रविशति पन्नगोदरं क्वथ तनौ पशुपकुले सवात्सके विदन्निदं त्वमपि विवेशितप्रभो सुहृज्जनं विशरणमाशु रक्षितुम् गलोदरे विपुलितवर्ष्मणा त्वया महोरगे लुठति निरुद्धमारुते धृतं भवान् विदलितकण्ठमण्डलः विमोचयन् पशून् विनिर्ययौ क्षणं दिवि त्वदुपगमार्तमास्थितं महासुरप्रभवमहो महो महत् विनिर्गते त्वयि तु निलीनमञ्जसा नभस्थलेन नृतुरथो जगुःसुराः सविस्मयः कमलभवादिभिः सुरैः अनुधृतस्तदनुगतः कुमारकैः दिने पुनस्तरुणदशामुपेयुषी स्वकैर्भवानतनुत भोजनोत्सवम् विषाणिकामपि मुरलीं नितम्बके निवेशयन् कबलधरः कराम्बुजे प्रहासयन् कलवचनैः कुमारकान् बुभोजितत्रिदशगणैर्मुदानुतः सुखाशनन् त्विह तव गोपमण्डले मखाशनात् प्रियमिव देवमण्डले इति स्तुतस्त्रिदशवरैर्जगत्पते मरुत्पुरी निलय गदात् प्रपाहि माम्। ओम श्री हरे नमः। सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। नारायण अखिल गुरो भगवन् नमस्ते।